भक्तों, सुदर्शन चक्र भगवान विष्णु का शस्त्र है। शास्त्रों में वर्णित है कि वह किसी भी दिशा अथवा किसी भी लोक में जाकर वंचित लक्ष्य को भेदने और उसको खोजने में सक्षम है। भक्तों, इसकी साधना से भक्तों को कई प्रकार के लाभ तथा विष्णु जी का आशीर्वाद प्राप्त होता है। इसकी पूजा के लिए दीपक जलाकर पूर्व अथवा उत्तर दिशा की ओर मुँह कर बैठकर इस मंत्र को पूरे विश्वास के साथ एक माला यानी कि 108 बार प्रतिदिन जाप करने से भगवान विष्णु का आशीर्वाद प्राप्त होता है। तो चलिए भक्तों, आज हम भगवान विष्णु के आशीर्वाद को प्राप्त करने हेतु इस मंत्र का एक माला यानी कि 108 बार जाप कर लेते हैं। पर भक्तों, मंत्र जाप करने से पहले मेरी आप सभी से विनती है कि आप सभी सत्य सनातनी चैनल को सब्सक्राइब कर, वीडियो को लाइक कर, कमेंट में जय श्री हरि विष्णु लिखना ना भूलें। चलिए भक्तों, मंत्र जाप आरंभ करते हैं। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो
नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं
च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं
नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं
नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहो शास्त्रवान्
यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशास्त्रवान्
नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुशस्त्रवान् यस्य स्मरेण मात्रेण कृतं नष्टं च लभ्यते।